पयामि नमस्करोमि पुष्पमालिकां दत्वा माल्यादिनी सुगंधिनी मालत्यादिनी वै प्रभो मयार्तानि पूजार्थं पयामि नमस्करोमि पुष्पमालिकां दत्वा माल्यादिनी सुगंधिनी मालत्यादिनी वै प्रभु मयार्तानि पूजार्थं नमस्करोमि। इस शिला ने वंदन करी आपो या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतदिया। श्रावण मासे प्रथमे पक्षे द्वितीय पक्षे अद्य परम चतुर्थ्यां परम पंचम्यां तिथौ अद्य वासरस्तु भृगुवासरा निमित्ताय ब्रह्मादि काश्यप गोत्रोत्पन्नोऽहं वेद शाखारहितस्य। अपने पिताजीનું નામ? रजनीकांत भाई आत्मजम भूपेन्द्र भाई नामने स परिवाराः स भक्तजनाः स ग्रामजनाः यजमानो अहम। आपे बोलવાનું છે દરેકે મમ આત્મનઃ શ્રુતિ। ભાવો ગુજરાતીઓ અહીં આવી અને મોટી સંખ્યામાં માતાજીના દર્શન કરે છે ભારત વર્ષમાંથી અને વિદેશ। पयामि नमस्करोमि पुष्पमालिकां दत्वा माल्यादिनी सुगंधिनी मालत्यादिनी वै प्रभु मयार्तानि पूजार्थं नमस्करोमि। इस शिला ने वंदन करी आपो या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतदिया। श्रावण मासे प्रथमे पक्षे द्वितीय पक्षे अद्य परम चतुर्थ्यां परम पंचम्यां तिथौ अद्य वासरस्तु भृगुवासरा निमित्ताय ब्रह्मादि काश्यप गोत्रोत्पन्नोऽहं वेद शाखारहितस्य। अपने पिताजीનું નામ? रजनीकांत भाई आत्मजम भूपेन्द्र भाई नामने स परिवाराः स भक्तजनाः स ग्रामजनाः यजमानो अहम। आपे बोलવાનું છે દરેકે મમ આત્મનઃ શ્રુતિ। ભાવો ગુજરાતીઓ અહીં આવી અને મોટી સંખ્યામાં માતાજીના દર્શન કરે છે ભારત વર્ષમાંથી અને વિદેશ।